नमस्सर्वेभ्यः सुस्सायं च। इदानीम् आदौ बहुव्रीहिसमासं पठामः। अन्यपदार्थप्रधानः बहुव्रीहिसमासः भवति। यस्मिन् समासे समस्तपदस्य केषामपि विग्रहपदानाम् अर्थः प्रधानः नास्ति चेत् तेभ्यः अन्यपदार्थः प्रधानः अस्ति चेत् सः बहुव्रीहिसमासः भवति। बहुव्रीहिसमस्तपदे अनेकप्रथमान्तपदानि परस्परं मिलित्वा एकं समस्तपदं भवति। उदाहरणानि: पीतम् अम्बरं यस्य सः पीताम्बरः। अत्र पीतम् अम्बरं प्रथमाविभक्ति पदद्वयमस्ति, किन्तु समस्तपदस्य अर्थे पीतम् इति वर्णः अपि नास्ति, अम्बरम् इत्युक्ते वस्त्रम् इति अर्थः अपि नास्ति, किन्तु पीताम्बरः कः? कृष्णः, श्रीकृष्णः, भगवान् श्रीकृष्णः। तत्र अन्यपदार्थः प्रधानः अभवत्। यशः एव धनं यस्य सः यशोधनः। तत्र यशः कीर्तिः इति अर्थः अपि नास्ति, धनम् इति अर्थः अपि नास्ति। यशोधनः इति कस्यचित् नाम अस्ति। जितानि इन्द्रियाणि येन सः जितेन्द्रियः। जितानि विजयं प्राप्तानि, इन्द्रियाणि अस्माकं बाह्येन्द्रियाणि, आन्तरेन्द्रियाणि, मनः अपि इन्द्रियमस्ति। एवम् इन्द्रियाणि इति अर्थः अपि नास्ति। जयम् इति जितानि इत्यस्य अर्थः अपि नास्ति। जितेन्द्रियः इत्युक्ते यः इन्द्रियस्य जयं कृतवान्, इत्युक्ते सन्यासी, यः संयमी अस्ति सः। तर्हि तत्र अन्यपदार्थः प्रधानः भवति। द्वितीयादि सप्तम्यन्तविभक्त्यर्थः यत्र अन्यपदार्थे विद्यते तत्र अयं बहुव्रीहिसमासः भवति। एवं च समानाधिकरणानाम् अन्यपदार्थे बहुव्रीहिः इति अवधेयम्। अत्र समानाधिकरणे अस्ति किं? पीतम् अम्बरं, यशः धनं। यशस् इति सकारान्त नपुंसकलिङ्गशब्दः अस्ति, धनमपि नपुंसकलिङ्गशब्दः। जितानि इन्द्रियाणि, इन्द्रियाणि बहुवचने अस्ति, जितानि इत्यपि बहुवचने अस्ति। तर्हि विशेषणविशेष्य पदं समानविभक्ति लिङ्गवचने भवति चेदपि अर्थः तु भिन्नः भवति। तत्र श्लोकः वर्तते: सप्तभिराख्याभिर्वा विख्यातो यः स वै बहुव्रीहिः अन्यपदार्थो मुख्यः कथितो विबुधैर्बहुव्रीहौ द्वाभ्यां पदाभ्यां बहुभिः पदैर्या संख्योभयो सा पदयोः पदाग्रे यस्याभवत् पूर्वपदे सहश्च दिगन्तरालव्यतिहारलक्ष्मा। उदाहरणानि अपि श्लोके वर्तन्ते। द्विपदानां प्राप्ताग्निमेवम् ऊढरधानधाश्वान् तूणे समुद्धृतमरं च बहन् जवेन रुद्रो बिवीरपुरुषास पुरो बिभेद
देवैश्च दत्तपशुरेव महाबलः सन्. अत्र प्राप्ताग्निम्, ऊढरथः, वीरपुरुषाः, महाबलः. द्विपदान बहुव्रीहिसमासस्य उदाहरणानि सन्ति. बहुपदान नीलोत्पलवपुः पातु श्रीमत्पीताम्बरो हरिः, यस्य प्रसादात् कुब्जाभूद्दिव्यत्रिदश विग्रहाः. अत्र उदाहरणे नीलोत्पलवपुः, श्रीमत्पीताम्बरः. संख्योभयपदान, उभयपदमपि संख्याशब्दः वर्तते चेत् उदाहरणं पश्यतु. काननेऽस्मिन्नहो राजन् द्वित्रै आमासितो जनैः, लभ्यन्ते पञ्चशा नागा इत्यूचुर्बलिनः प्रभुम्. अत्र द्वित्रैः पञ्चशा बहुव्रीहि समस्तपदं वर्तते. संख्योत्तरपदान ब्राह्मणाः कतिवा रुद्रा वदन्तमिति संख्यया, कुशलस्त्वेकया युक्त्या वदेत् उपदशा इति. अत्र उपदशा बहुव्रीहिसमासस्य उदाहरणमस्ति. सह पूर्वपदाना सकला सहसन्ताना, सकला अपि वाडवाः, प्रोजुस्वस्ति महीपाय, सहपुत्राय सन्ततम्. अत्र सहसन्तानाः, सहपुत्राय बहुव्रीहिसमासः. दिगन्धराललक्षणानां विद्युदुत्तरपूर्वायाम् अमोघाः महिताथवा, यदि दक्षिणपूर्वायां वृष्टिर्नैव भवेत् तदा. अत्र उत्तरपूर्वायाम्, उत्तरपूर्व बहुव्रीहिसमासः. व्यतिहारलक्षणानां बाहुबाहविकेशाञ्चित् मुष्टिमुष्ट्यद्भुतं तथा, केशाकेश्यभवद्युद्धं वानराणां च राक्षसाम्. अत्र बाहुबाहवि, मुष्टिमुष्टि, केशाकेशि बहुव्रीहिसमासस्य उदाहरणानि सन्ति. क्वचित् सप्तम्यन्तादि प्रथमान्तपदयोः बहुव्रीहिसमासः भवति. यथा नीलः कण्ठे यस्य सः, नीलकण्ठः. अत्र नीलः प्रथमाविभक्त्यामस्ति, कण्ठे सप्तमीविभक्त्यामस्ति चेदपि तत्र बहुव्रीहिसमासः भवति नीलकण्ठः. अर्थः कः? शिवः. क्वचित् उपमागर्भितबहुव्रीहिसमासः भवति. यथा चन्द्रस्य कान्तिरिव कान्तिर्यस्य सः, चन्द्रकान्तिः. तत्र अर्थः तु भिन्नः कश्चित् भवति, किन्तु चन्द्रस्य कान्तिः इव अत्र उपमा भवति चेदपि बहुव्रीहिसमासः चन्द्रकान्तिः इति रूपम्. क्वचित् नञ्पदेन सह उपसर्गेण सह संख्यावाचक पूर्वपदेन सह अपि बहुव्रीहिसमासः भवति. यथा अविद्यमानः पुत्रः यस्य सः अपुत्रः,
न पुत्रः अपुत्रः, अब्राह्मणः न ब्राह्मणः अब्राह्मणः, न अश्वः अनश्वः इतिवत्, किन्तु तत्सर्वं नञ् तत्पुरुषः अस्ति। अत्र किमस्ति? अकार नञ् अर्थे अस्ति चेदपि अत्र बहुव्रीहिसमासः अस्ति। अपुत्रः, अविद्यमानः पुत्रः यस्य सः अपुत्रः इति रूपः। निर्दयः, उपदशाः, एतत् सर्वं बहुव्रीहिसमासस्य उदाहरणानि सन्ति। क्वचित् तृतीयान्तपदेन सह सः शब्दः सः साकं सार्धं सहितम् इति अर्थेन भवति खलु, तत्रापि बहुव्रीहिसमासः भवति। कथम्? उदाहरणं, पुत्रेण सह सपुत्रः, सीतया सहितः ससीतः। अत्रापि सपुत्रः ससीतः सकारम् आदौ अस्ति इति कारणेन अव्ययी भावसमासः इति मा चिन्तयतु। अत्र सपुत्रः ससीतः बहुव्रीहिसमासः अस्ति। क्वचित् बहुव्रीहिसमासेषु तत्र अन्यपदार्थस्य प्रधानता न भवति। सर्वत्र बहुव्रीहिसमासः समस्तपदमस्ति चेत् तत्र अन्यपदार्थः एव प्रधानः इति मा चिन्तयतु। एवमपि रूपाणि सन्ति, यथा द्वौ वा त्रयो वा, द्वित्राः बहुव्रीहिसमासः अस्ति। पञ्च वा षड् वा, पञ्चशाः। अत्रापि बहुव्रीहिसमासः अस्ति। पञ्चशाः, द्वित्राः। बहुव्रीहिसमासेषु निष्ठान्तपदस्य पूर्वप्रयोगः भवति, यथा उदकं पीतं येन सह पीदोदकः। अत्र उदकं उदकपीतः इति नास्ति, रूपं कथमस्ति? पीतोदकः। एवं कृतकृत्यः इति उदाहरणम्। इदानीं द्वन्द्वसमासं पठामः। द्वन्द्वसमासे चकारबहुलः द्वन्द्वसमासः इत्युक्ते विग्रहपदेषु पदानां मध्ये किं भवति? चकारः भवति। यस्मिन् समासे सर्वाणि पदानि प्रधानाः सन्ति। अव्ययीभावे तु पूर्वपदं प्रधानमस्ति। तत्पुरुषसमासे अन्तिमपदं प्रधानमस्ति। बहुव्रीहिसमासे अन्यपदार्थः प्रधानः वर्तते। अत्र सर्वाणि पदानि प्रधानम्। तेषां मध्ये च इति योजकपदस्य अव्ययपदस्य लोपः अपि यदि समस्तपदे भवति चेत् सः द्वन्द्वसमासः भवति। यथा खडश्च पडश्च, खडः च पडः च, खडपडौ इति रूपम्। अत्र द्वन्द्वसमासः अस्ति। हरिश्च हरश्च, हरिहरौ। रामश्च कृष्णश्च, रामकृष्णौ। रामश्च लक्ष्मणश्च भरतश्च, रामलक्ष्मणभरताः। बहुवचनं जातं खलु, त्रयः। द्वन्द्वसमासे समस्तपदस्य लिङ्गः विग्रहपदयोः अन्तिमपदस्य लिङ्गः भवति। पदद्वयमस्ति। पूर्वपदं पुल्लिङ्गे अस्ति, द्वितीयपदं स्त्रीलिङ्गे अस्ति चेत् समस्तपदं स्त्रीलिङ्गे एव भवति। पूर्वपदं स्त्रीलिङ्गे अस्ति, द्वितीयपदं पुल्लिङ्गे अस्ति चेत् समस्तपदं पुल्लिङ्गे एव भवति। उदाहरणं पश्यामः। मयूरी च कुक्कुटश्च, मयूरी कुक्कुटः, मयूरी कुक्कुटौ इति रूपम्। कुक्कुटश्च मयूरी च,
कुक्कुटमयूर्यौ इति रूपम्। द्वन्द्वसमासः उभयपदार्थप्रधानः सर्वपदार्थप्रधानः वा भवति। यथा खडपडौ इत्यत्र खडपडयोः मुख्यत्वेन प्रतीतिः, हरिहर गुरवः इत्यादौ च। अत्र हरिः हरः गुरुः त्रयः अपि प्रधानः, त्रयाणां मुख्यत्वेन प्रतीतिः। अत्र श्लोकः वर्तते, यस्मिन् समासे प्राधान्यमुभयोः स्यात् पदार्थयोः स हि द्वन्द्वो द्विधा ज्ञेयो बुधैरिति विनिश्चितः। बुधैः इत्युक्ते पण्डितैः। इतरेतरयोगाख्यः समाहाराह्वयस्तथा द्वाभ्यां पदाभ्यां बहुभिरुभौ चेदि चतुर्विधः। अर्थात द्वन्द्वसमासः चतुर्विधः। केचते समुच्चयः, अन्वाचयः, इतरेतरयोगः, समाहारः चेति। उदाहरणानि पश्यामः। समुच्चयः, समुच्चयद्वन्द्वस्य द्वन्द्वः इत्युक्ते परस्परनिरपेक्षस्य अनेकस्य एकस्मिन् अन्वयः। यथा ईश्वरं गुरुं च भजस्व। अन्वाचयः, अन्यतरस्य आनुषङ्गिकत्वेन अन्वयः। यथा भिक्षामडगाञ्च आनय। अत्र उभयत्र असामर्थ्यात् न समासः, अत्र समासः न भवति। इतरेतरयोगः, मिलितानाम् अन्वयः इतरेतरयोगः। अर्थात् परस्परसापेक्षसमुदितस्य एकक्रियाम् अन्वये सति इतरेतरयोगनाम द्वन्द्वसमासो भवति। यथा धवश्च खदिरश्च, धव खदिरौ छिन्धि। अत्र धव खदिरयोः सहैव, धव खदिराभ्यां सहैव छेदनक्रियायाम् अन्वयेन परस्परसाहित्यात् सामर्थ्यप्रयुक्तः समासः, उभयोः प्राधान्यं च। एवं रामकृष्णौ शिवकेशवौ इत्यादयः उदाहरणानि। समाहारः, समूहः, समाहारः। अत्र समुदायस्य प्राधान्यात् एकत्वाच्च नपुंसकत्वम् एकवचनत्वं चेति समाहारनियमः। इत्युक्ते अत्र समाहारद्वन्द्वसमासे एकाधिकपदानि, एकाधिक नास्ति, बहूनि पदानि भवन्ति। तत्र समस्तपदस्य लिङ्गः, समस्तपदं नपुंसकलिङ्गे एव भवति, एकवचने एव भवति। यथा संज्ञा च परिभाषा च तयोः समाहारः संज्ञापरिभाषम्। एवं पाणिः च पादः च पाणिपादम्, रथिकाश्वारोहम् इत्यादि। इतोपि अस्ति अहश्च दिवाश्च, अहर्दिवम्, आहारश्च निद्रा च भयश्च, आहार निद्रा भयम्।
इतरेतरयोगे पदानां परस्परसम्बन्धमात्रं प्रतीयते। समाहारे तु समाहारस्यापि प्रतीतिः इत्यनयोः वैलक्षण्यम्। तथा इत्युक्ते इतरेतरद्वन्द्वस्य समाहारद्वन्द्वस्य च मितः भेदः कः? यत्र द्वित्वं बहुत्वं च सद्वन्द्व इतरेतरः समाहारः स विज्ञेयो यत्रैकत्वं नपुंसकम्। इतरेतरद्वन्द्वे किम् आसीत्? रामकृष्णौ द्विवचने भवति, बहुवचने भवति, किन्तु समाहारद्वन्द्वः तु एकवचने एव भवति, नपुंसकलिङ्गे अपि भवति इति तयोः मध्ये भेदः। द्वन्द्वसमासे अल्प अच्पदानां पूज्यवाचकानां धिसंज्ञकानां पूर्वप्रयोगो भवति। यथा शिवकेशवौ तापसपर्वतौ हरिहरौ। ब्राह्मणादिवर्णानां तु क्रमेण पूर्वप्रयोगः। यथा ब्राह्मणक्षत्रियविशूद्राः। आदौ किं पदम् आगच्छति इत्येव वदति। भ्रातुश्च जायसः। यथा युधिष्ठिरार्जुनौ इत्यादि। यः ज्येष्ठः भवति तस्य नाम एव आदौ भवितव्यम्। समानाक्षर ऋतुनक्षत्राणां च क्रमेण पूर्वप्रयोगः। यथा हेमन्तशिशिरवसन्ताः, कृत्तिकारोहिण्यौ इत्यादि। अप्राणिवाचकानां प्राण्यङ्गानां च समाहारद्वन्द्व एव। यथा कुशकाशं, खानाशष्कुलि, पाणिपादम्। अत्र पदद्वयमेव अस्ति। यथा रामः च कृष्णः च रामकृष्णौ, किन्तु अत्र पाणिः च पादः च पाणिपादम् इति अत्र समाहारद्वन्द्वः एव भवति। किमर्थम्? अप्राणिवाचकः, प्राणि अङ्गः अस्ति। प्राणि इत्युक्ते अत्र कीटः इति अर्थः नास्ति। यस्य जीवः वर्तते स एव प्राणि। किन्तु अप्राणि, रामः कृष्णः प्राणि एव, तस्य जीवः वर्तते, रामस्य जीवः वर्तते, कृष्णस्य जीवः वर्तते। किन्तु पाणिः, पादः, अङ्गः, प्राण्याः अङ्गः खलु, तत्र प्राणेः अङ्गः। अत्र किम् अस्ति? अप्राणिवाचकः अस्ति इति कारणेन अत्र समाहारद्वन्द्वः एव भवति। अतः नपुंसकलिङ्गे एव समस्तपदं भवति। अचेतनानां भिन्नलिङ्गानां नदीनां देशवाचकानां ग्रामवाचकानां क्षुद्रजन्तुवाचकशब्दानां येषां च विरोधः शाश्वतिकः तेषां च समाहारद्वन्द्व एव। कुत्र कुत्र समाहारद्वन्द्वः भवति इति अत्र वदति। यथा अचेतनानाम् उदाहरणं गोधूमचणकं। भिन्नलिङ्गानां नदीनाम् उदाहरणं गङ्गाशोणं। देशवाचकानाम् उदाहरणम् अङ्गवङ्गम्। अङ्गराज्यस्य राजा आसीत् कः? कर्णः। राज्यस्य नाम अस्ति अङ्ग। वङ्गराज्यः इत्युक्ते इदानीन्तन बङ्गा, तदपि राज्यस्य नाम अस्ति। तर्हि तत्र समाहारद्वन्द्वः अङ्गवङ्गम्। ग्रामवाचकानां मधुरा पाडलिपुत्रम्। क्षुद्रजन्तुवाचकशब्दानां यूकालिक्षम्। येषां च विरोधः शाश्वतिकः तेषां च समाहारद्वन्द्व एव। अहिनकुलम्। अहि इत्युक्ते सर्पः। नकुलः जानाति खलु, मङ्गूस् इति।
आङ्ग्लभाषायां वदति। तयोः मितः सर्वदा विरोधः एव, सर्पस्य नकुलस्य च मितः। अतः अहिनकुलम् इति समाहारद्वन्द्वः एव भवति। चवर्गान्त दकारान्त षकारान्त हकारान्त समाहारद्वन्द्वेभ्यः समासान्तश् प्रत्ययोऽपि विहितः। तद्यथा वाक्त्वचं त्वक्स्रजं शमीदृशदं वाक्त्विषं छत्रोपानहम्। एषु सर्वत्र नपुंसकत्वम् एकत्वं च। किमर्थं? समाहारद्वन्द्वः अस्ति इति हेतुना। चतुर्विधद्वन्द्वस्य उदाहरणानि इदानीं श्लोकरूपेण शृणुमः। द्विपद इतरेतरयोगद्वन्द्वानां यतोर्बलेन समितौ निहतौ कंसरावणौ सूर्याचन्द्रमसूर्वश्यौ रामकृष्णावहं भजे। रामकृष्णौ अहं भजे। बहुपद इतरेतरयोगद्वन्द्वानां वापीकूपतडागानां महतां स्थापनादपि धर्मार्थकाममोक्षाश्च सिद्धन्त्यत्र न संशयः। द्विपदसमाहारद्वन्द्वानां शीतोष्णं सुखदुःखं वा सहमानो हि वर्तते नियम्य वाक्त्वचं सम्यक् सहि योगीति कथ्यते। बहुपदसमाहारद्वन्द्वानाम् उदाहरणम्। ढक्का मृदङ्गपडहं यस्य दध्वानमन्दिरे अश्वहस्तिरथं चास्तु भावुकं तस्य भूभृतः। एवं समासः सम्पूर्णः समाप्तः। धन्यवादः। श्वः कारकाणि पठामः। धन्यवादः।